श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ दशमोऽध्यायः। श्रीकृष्णन् द्वारकयै अडैदल्। शौनक उवाच हत्वा स्वरिक्तस्पृध आततायिनो युधिष्ठिरो धर्मभृतां वरिष्ठः सहानुजैः प्रत्यवरुद्धभोजनः कथं प्रवृत्तः किमकारशीत् ततः। सूत उवाच वंशं कुरोर्वंशदवाग्निनिर्हृतं संरोहयित्वा भवभावनो हरिः निवेशयित्वा निजराज्य ईश्वरो युधिष्ठिरं प्रीतमना बभूवः। निशम्य भीष्मोक्तमथाच्युतोक्तं प्रवृत्तविज्ञानविधूतविभ्रमः शशासगामिन्द्र इवाजिताश्रयः परिद्युपान्तामनुजानुवर्तितः कामं ववर्ष पर्जन्य सर्वकामदुघामहि सिहिसुस्मव्रजान् गावः पयसोधस्वतीर्मुदा नद्यः समुद्रा गिरयः स्वनस्पतिविरुधः फलन्त्योषधयः सर्वाः काममन्वृतु तस्य वै नाधयो व्याधयः क्लेशादैवभूतात्महेतवः अजातशत्रावभवन् जन्तूनां राज्ञी कर्हि चेत् उषित्वा हस्तिनपुरे मासान् कतिपयान् हरिः सुहृदां च विशोकाय स्वसुश्च प्रियकाम्यया आमन्त्र्य चाभ्यनुज्ञातः परिष्वज्याभिवाद्यतम् आरूरोहरथं कैश्चित् परिष्वक्तोऽभिवादितः सुभद्रा द्रौपदी कुन्ती विराटतनया तथा गान्धारी धृतराष्ट्रश्च युयुत्सुर्गौतमो यमौ मृगोदरश्च धौम्यश्च स्त्रियो मत्स्यसुतादयः न सेहिरे विमुह्यन्तो विरहं शार्ङ्गधन्वनः सत्सङ्गान्मुक्तदुःसङ्गो हातुं नोत्सहते बुधः कीर्त्यमानं यशो यस्य सकृदाकर्ण्यरोचनं तस्मिन्यस्तदियः पार्थाः सहेरन् विरहं कथं दर्शनस्पर्शसंलाभशयनासनभोजनैः सर्वे ते निमिषैरक्षैः तमनुद्रुतचेतसः वीक्षन्तः स्नेहसम्बद्धा विचेलुस्तत्र तत्रः न्यरुन्धन्नुद्गलत्बाष्पम् औत्कण्ठ्याद्देवकीसुते निर्यात्यघारान्नो भद्रम् इति स्यात् बान्धवस्त्रियः मृदङ्गशङ्खभैर्यश्च वीणापनवगो मुखाः दुन्धुर्यानकगण्ढात्याः नेदुर्दुन्दुभयस्तथा प्रासादशिखरारूढाः कुरुनार्योदिदृक्षया पवृषुः कुसुमैः कृष्णं प्रेमव्रीडास्मितेक्षणाः सितातपत्रं जग्राह मुक्तादामविभूषितं रत्नदण्डं गुडाकेशः प्रियः प्रियतमस्यः उद्धवः सात्यकिश्चैव व्यजने परमाद्भुते विकीर्यमानः कुसुमैः रेजे मधुपतिः पथि श्रूयन्ताशिषः सत्यास्तत्र तत्र द्विजेरिताः नानुरूपानुरूपाश्च निर्गुणस्य गुणात्मनः
अन्योन्यमासीत् सञ्जल्पः उत्तमश्लोकचेतसां कौरवेन्द्रपुरस्त्रीणां सर्वश्रुतिमनोहरः स वै किलायं पुरुषः पुरातनो य एक आसीद विशेष आत्मनि अग्रे गुणेभ्यो जगतात्मनीश्वरे निमीलितात्मन्निशि सुप्तशक्तिषु स एव भूयो निजवीर्यचोदितां स्वजीवमायां प्रकृतिं सिसृक्षतीम् अनामरूपात्मनिरूपनाम्नि विदित्समानोऽनुससारशास्त्रकृत् स वा अयं यत्पदमत्र सूरयो जितेन्द्रिया निर्जितम् आतरिष्वनः पश्यन्ति भक्त्युत्कलिताम् अलात्मना नन्वेष सत्वं परिमार्ष्टुमर्हति स वा अयं सख्यनुगीतसत्कथो वेदेषु गुह्येषु सगुह्यवादिभिः य एक ईशो जगतात्मलीलया सृजत्यवत्यत्ति न तत्र सज्जते यदा ह्यधर्मेण तमाधियो नृपाः जीवन्ति तत्रैष हि सत्त्वतः किल धत्ते भगं सत्यमृतं दयां यशो भवाय रूपाणि दधत्युगे युगे अहो अलं श्लाघ्यतमं यदोः कुलम् अहो अलं पुण्यतमं मधोर्वणं यदेश पुंसां वृषभः श्रियः पतिः स्वजन्मना संक्रमणेन चाञ्चति अहो बतस्वर्यशसस्तिरस्करी कुशस्थली पुण्ययशस्करी भुवः पश्यन्ति नित्यं यदनुग्रहेशितं स्मितावलोकं स्वपतिं स्मयत्प्रजाः नूनं व्रतस्नानहुताधिनेश्वरः समर्चितो ह्यस्य गृहीतपाणिभिः पिबन्ति यासख्यधरामृतं मुहुः रजस्त्रियः सम्मुमुहुर्यदाशयाः या वीर्यशुल्केन हृदा स्वयंवरे प्रमथ्य चैत्यप्रमुखान् हि सुष्मिनः प्रत्युम्नसाम्भाम्बसुधादयोपराः याश्चाहृता भौमवधे सहस्रशः एताः परं स्त्रीत्वम् अभास्तपेशलं निरस्तशौचं भतसाधु कुर्वते यासां गृहात् पुष्करलोक्षणः पतिः न जात्वपैत्या हृदि स्पृशन् एवं विदा गदन्तीनां सगिरः पुरयोषितां निरीक्षणेनाभिनन्दन् सस्मितेन ययौ हरिः अजातशत्रुः पृतनां गोपीथाय मधुद्विषः परेभ्यः शङ्कितस्नेहात् प्रायुङ्क्तचतुरङ्गिणीम् अथ दूरागतान् शौरिः गौरवान् विरहातुरान् संनिवर्त्य दृढं स्निग्धान् प्रायात् स्वनगरीं प्रियैः कुरुजाङ्गलपाञ्चालान् शूरसेनान् सयामुनान् ब्रह्मावर्तं कुरुक्षेत्रं मत्स्यान् सारस्वतानथ मरुधन्वमतिक्रम्य सौवीराभीरयोः परान् आनर्तान् भार्गवो भागाश्रान्तवाहो मनाक्विभुः तत्र तत्रत्यैर्हरिः प्रत्युद्यतार्हणः सायं भेजे दिशं पश्चाद्गविष्ठो गां गतस्तदा ते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषिकोपाख्याने श्रीकृष्णद्वारकागमनं नाम 10मोऽध्यायः। हरे नमः हरे नमः हरे नमः।